अथ ध्यानम् लौहित्यनिर्जितजपा
जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि दरिद्राणां चिन्तामणि दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ गुणनिका जन्मजलधौ गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा निमग्नानां दंष्ट्रा निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति मुररिपुवराहस्य भवति मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यां त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः अभयवरदो दैवतगणः अभयवरदो दैवतगणः त्वमेका नैवासि त्वमेका नैवासि त्वमेका नैवासि प्रकटितवराभीत्यभिनया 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 भयात्रातुं दातुं भयात्रातुं दातुं भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् फलमपि च वाञ्छासमधिकम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां शरण्ये लोकानां शरण्ये लोकानां तव हि चरणावेव निपुणौ तव हि चरणावेव निपुणो तव हि चरणावेव निपुणो हरिस्त्वामाराध्य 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 प्रणतजनसौभाग्यजननीं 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 पुरानारी भूत्वा पुराणानि भूत्वा पुराणानि भूत्वा पुररिपुमपि क्षोभमनयत् पुररिपुमपि क्षोभमनयत् पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा स्मरोऽपि त्वां नत्वा स्मरोऽपि त्वां नत्वा प्रतिनयनलेह्येन वपुषा प्रतिनयनलेह्येन वपुषा प्रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः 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 प्रभवति हि मोह